मंत्र पुष्पांजलिः ओम जनेन जन्मय जन्त देवास्तानि धर्मानि प्रथम न्यासन्नाते हनागं महिमा तदंतजन पूर्वे साध्याः सन्ति देवाः गणजन जय जय करुणाब्धे श्री महादेव शंभो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनेन यथा ज्ञानेन यथा लब्धोपचारैः पूजन पूर्वक पंचामृत अभिषेक कर्मणाख्येन तेन श्री काशी विश्वेश्वर धाम सदा शिवादिदेवताः सांगाः सपरिवाराः सायुधाः सशक्तिकाः सवाहनाः सगणाः प्रियन्तां नमः मंत्राघातफला सन्तो प्रला सन्तु मनोरथाः शत्रूणां बुद्धिनाशोऽस्तु मित्राणां हृदयस्तव नमः पार्वती पतये